Hi guys, welcome to Raghabar channel. ଗୁରୁ ଦିବସ ଉପଲକ୍ଷେ ଆପଣମାନଙ୍କ ପାଖକୁ ଆସି ଏକ ପହଞ୍ଚିଛି ନୂଆ ଭିଡ଼ିଓ, ଏକ ନ୍ୟୁ ସଙ୍ଗରେ। ପୁଣି ଆମେମାନେ ଭେଟ ହେଇଛେ ଏହି ଚ୍ୟାନେଲ୍ ମାଧ୍ୟମରେ। ଆସନ୍ତୁ, ସେ ଗୀତଟିର ନାଁ ଶୁଣି ରଖନ୍ତୁ, ଓମ୍ ଗୁରୁ ବ୍ରହ୍ମାୟ ନମଃ। अस्य गुरुविष्णुस्य गुरुदेवस्य महेश्वरं गुरु साक्षात् परं ब्रह्मस्य तस्मै श्रीगुरवे नमः। ॐ गुरुदेवाय नमः। ॐ गुरुदेवाय नमः। ॐ गुरुब्रह्मस्य गुरुविष्णुस्य गुरुदेवस्य महेश्वर गुरु साक्षात् परं ब्रह्मस्य तस्मै श्रीगुरवे नमः। सर्वे भवन्तु सुखेनं, सेवतु गुरुचरणं, सर्वभद्रं रसे हरतु दुःखेनं। सर्वभवतु सुखेनं, सेवतु गुरुचरणं, सर्वभद्रं नम्रस्य हरतु मातृदुःखेन। ॐ परं ब्रह्मस्य परमरुद्रस्य परमभद्रं परमेश्वरं शान्तकारस्य शान्तमूर्तिस्य शिक्षादीक्षा गुरवे नमः। ॐ गुरुदेवाय नमः। ॐ विद्यादाताय नमः। ॐ गुरुदेवाय नमः। ॐ विद्यादेताय नमः। रूपेस्य पितृरूपेस्य पश्यतु गुरु तुमे सदा 33 कोटि दर्भसेवस्य जयत गुरु पाद नमः, जयत गुरु पाद नमः। अन्धारपथस्य पथिकतमेव पथभ्रष्ट तु पथ पद्धति न्यायमूर्तिस्य शान्तमूर्तिस्य ॐ गुरुदेवाय च नमः। ॐ गुरुदेवाय नमः। ॐ विद्यादाताय नमः। ॐ गुरुदेवाय नमः। ॐ विद्यादाताय नमः। ॐ गुरुब्रह्मस्य गुरुविष्णुस्य गुरुदेवस्य महेश्वरं गुरु साक्षात् परं ब्रह्मस्य तस्मै श्री गुरवे नमः। ॐ गुरुब्रह्मस्य गुरुविष्णुस्य गुरुदेवस्य महेश्वरं ॐ गुरु साक्षात् परं ब्रह्मस्य तस्मै श्री गुरवे नमः। ॐ गुरुदेवाय नमः। ॐ गुरुदेवाय नमः। ହାଇ ଗାଇସ୍, ଯଦି ଭିଡ଼ିଓ ଭଲ ଲାଗିଥିବ, ଭିଡ଼ିଓ ଗୋଟେ ଲାଇକ୍, ସେୟାର ଆଉ ସବସ୍କ୍ରାଇବ କର। ମୋ ସହିତ ଯୋଡ଼ିବ ଏକ ନୂଆ ଭିଡ଼ିଓ ମାଧ୍ୟମରେ।